श्रीगणेशाय नमः। ॐ प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादे सुरनायकवृन्दवन्द्यं प्रातर्नमामि चतुराननवन्द्यमान मिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयुः शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोक दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशन हव्यवाह मुत्साहवर्धनमहं सूतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्रीगणेशाय नमः। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टाविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ ह्रां ह्रीं ह्रं ह्रीं ह्रूं ह्रः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्तवं हि सततं मोदकप्रियः सिन्दूरारुणवस्त्रे च पूजितो वरदायकः इदं गणपतिं स्तोत्रं यः पठेद्भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्न मुञ्चते। श्रीगणेशाय नमः। ॐ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठिन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकर प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिं स्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशाय नमः। ॐ नमस्ते विकटायैव मायामायिकरूपिणे वामाङ्गे संज्ञया युक्ता दक्षिणाङ्गे च भानवे तयोर्योगे गणाधीश सिद्धिबुद्धिर्पतिर्मतः गजाननादिचिह्नैः च संयुतस्ते नमो नमः। एकमेवाद्वितीयं यद्ब्रह्म त्वद्वर्णये कथं धन्योऽहं सर्वभावेन देवं दृष्ट्वा गजाननं गजाननाय सर्वादि पूज्याय परमात्मने हेरम्बाय सदा ज्येष्ठराजाय ते नमो नमः। परेशाय महाविघ्ननाशनाय महात्मने दुरात्मभ्यो महाविघ्नदायकाय नमो नमः। अनाथाय सनाथानां नाथाय सर्वदायिने अनाथानां प्रणाथाय नाथनाथाय ते नमः। अनन्तविभवायैव अनन्तमायाप्रधारिणे ब्रह्मणस्पतये तोभ्यं कवये ते नमो नमः। मूषकवाहनायैव सर्वान्तरप्रचारिणे मूषकध्वजिने तोभ्यं मयूरेश नमोस्तुते किं स्तौमि त्वां गणाधीश पञ्चचित्तप्रचालक अतोऽहं प्रणमाम्येव तेन तुष्टो भव प्रभो। एवं संस्तुवतस्तस्य भक्त्या रोमोद्गमो भवत् रुद्धकण्ठं प्रनृत्यं तं गणेशस्तं जगादः मदीयस्तवनं चेदं सर्वदं सम्भविष्यते त्वया कृतं पठिद्यच्च शृणुयात् तस्य सर्वदा यं यमिच्छति तं तं तु दास्यामि स्तोत्रपाठतः सन्तुष्टं ते ब्रह्ममयं करिष्यामि महामते।
श्रीगणेशाय नमः। ॐ नमाम्यहं ऋषिकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणमनामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियप्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिं आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्रवक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठमेकं रूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं सर्वयज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासधातं महेश्वरं सर्वसौख्यमहासौख्यं साङ्ख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीशमजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासौ महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्काय कर्मभिः। श्रीगणेशाय नमः। ॐ श्रीपाद पातु मे पादावरु सिद्धासनस्थितः पायाद्दिगम्बरो गुह्यं नृहरिः पातु मे कटिं नाभिं पातु जगत्स्रष्टो दरं पातु दलोदरः कृपालु पातु हृदयं षड्भुज पातु मे भुजो स्रकुण्डिशूलडमरु शङ्खचक्रधर करा पातु कण्ठौ कम्बुकण्ठः सुमुख पातु मे मुखं जिह्वां मे वेदवाक् पातु नेत्रे मे पातु दिव्यद्रो नासिकां पातु गन्धात्मा पातु पुण्यश्रव श्रुते ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वेशः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टादधस्ताच्च पृष्ठतः पार्श्वतोऽग्रजः अन्तर्बहिश्च मां नित्यं नानारूपधरोऽवतु वर्जितं कवचैनाव्यात् स्थानं मे दिव्यदर्शनः राजतः शत्रुतो हिंस्रा दुष्प्रयोगादितो धतः आधिव्याधिभयार्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्र स्त्रीपुत्र पशुकिङ्करा ज्ञातिंश्च पातु नित्यं मेन सुयानन्दवर्धनः बालोन्मत्तपिशाचाभो युनिट्सन्धिषु पातु मां भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः ये तत्कवचं संज्ञा ह्यद्भक्तिभावितः सर्वानर्थविनिर्मुक्तो गृहपीडा विवर्जितः भूतप्रेतापिशाचादैर्दैवरप्यपराजितः भुक्त्वात्र दिव्यभोगान् देहान्ते तत्पदं व्रजे।